वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते स्वागतं व्याहरामः। जे रामकृष्णः इति मम अभिधानं तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति पाठशालायाः पाठ्यक्रमानुसारेण नवाह्निके महाभाष्ये पस्पशाह्निकसम्बद्धाः विषयाः अस्माभिः विचार्यन्ते। अद्य शब्दानुशासनस्य आनुषङ्गिकप्रयोजनानां विषये विचारः क्रियते। प्रयोजनानि द्विविधानि भवन्ति। मुख्यप्रयोजनानि आनुषङ्गिकप्रयोजनानि इति। मुख्यप्रयोजनत्वं नाम किम्? एवमेव आनुषङ्गिकप्रयोजनत्वं नाम किम् इत्येवम् अनयोः द्वयोः मुख्य आनुषङ्गिकप्रयोजनयोः लक्षणम् अद्य विचार्यते। एवमेव शब्दानुशासनस्य 13 आनुषङ्गिकप्रयोजनानि सन्ति। ते सुराः, दुष्टशब्दः, यदधीतम् इत्येवं यानि आनुषङ्गिकप्रयोजनानि 13 सन्ति, तेषां विषये क्रमेण एकैकस्यापि आनुषङ्गिकप्रयोजनस्य विचारः क्रियते। कानि पुनः शब्दानुशासनस्य प्रयोजनानि इति महाभाष्ये शङ्का कृता। समाधानमुक्तं रक्षोहागमलघ्वसन्देहाः प्रयोजनम् इति। तेषां विषये अस्माभिः विस्तरेण विचारितञ्च। तदनन्तरम् आनुषङ्गिकप्रयोजनानि 13 यथा ते सुराः, दुष्टशब्दः, यदधीतं, यस्तु प्रयुङ्क्ते, अविद्वांसः विभक्तिं कुर्वन्ति, यो वा इमां 4 उतत्वः सक्तुमिव सारस्वतीं दशम्यां पुत्रस्य सुदेवो असि वरुण इत्येवम् आनुषङ्गिकप्रयोजनानि 13 प्रोक्तानि। आदौ मुख्यप्रयोजनानां विचारावसरे एकैकस्य प्रयोजनस्य विषये भगवता पतञ्जलिना वर्णितं यथा आद्यं प्रयोजनं रक्षा, रक्षार्थं वेदानाम् अध्येयं व्याकरणम्, लोपागम वर्ण विकारज्ञो हि सम्यक् वेदान् परिपालयिष्यति इति आद्यस्य प्रयोजन विषये प्रोक्तम्। तदनन्तरम् ऊहः खल्वपि न सर्वैः लिङ्गैः सर्वाभिश्च विभक्तिभिः वेदे मन्त्रा निगदिताः ते च अवश्यं यथार्थं यज्ञगतेन विपरिणमितव्याः तांश्च अवैयाकरणः न शक्नोति तस्मादध्येयं व्याकरणम् इत्येवम् ऊहः विचारितः। तदनन्तरं तृतीयं प्रयोजनम् आगमः खल्वपि ब्राह्मणेन निष्कारणो धर्मः षडङ्गो वेदोऽध्येयो ज्ञेयः इति। ततः चतुर्थं प्रयोजनं लघ्वर्थं च अध्येयं व्याकरणम्। पञ्चमं प्रयोजनम् असन्देहार्थं च अध्येयं व्याकरणम्। स्थूलपुरुषतीम् आग्निवारिणीम् अनड्वाहीम् आलभेता इत्यत्र किं स्थूला चासौ पृशति च स्थूलपृशति इति कर्मधारयः उत स्थूलानि पृशन्ति यस्यां सा स्थूलपृशति इति बहुव्रीहिर्वा इत्येवं रीत्या तत्र अन्ते बहुव्रीहिरेव न कर्मधारयः इत्येवं रीत्या व्याकरणशास्त्राध्ययनस्य मुख्यप्रयोजनानि महता विस्तरेण प्रतिपादितानि महाभाष्ये। सम्प्रति
आनुषङ्गिकप्रयोजनानि वर्ण्यन्ते। तत्र पूर्वम् उपोद्घातकथनावसरे मया उक्तं प्रयोजनं द्विविधं भवति, मुख्यं प्रयोजनम् आनुषङ्गिकप्रयोजनम् इति। प्रयोजनमनुद्दिश्य न मन्दोऽपि प्रवर्तते इत्याभाणकम्। यः कोऽपि जनः यस्मिन् कस्मिंश्चित् कर्मणि तदानीमेव प्रवर्तते यदा तस्य कर्मणः आचरेण किञ्चित् प्रयोजनमस्ति, अन्यथा तु सः न प्रवर्तते। अत एव शास्त्रग्रन्थेष्वपि अनुबन्धचतुष्टयम् इति ये चत्वारः अनुबन्धाः उक्ताः, तेषु अनुबन्धेषु प्रयोजनम् इत्याख्योऽपि अनुबन्धः अन्यतमः भवतु। सम्प्रति प्रयोजनस्य द्वैविध्यं प्रोक्तम्। कथं? मुख्यम् आनुषङ्गिकञ्च इति। मुख्यप्रयोजनस्य लक्षणम् एवं वक्तुं शक्यते यथा अन्येच्छा अनधीन इच्छा विषयत्वं मुख्यप्रयोजनत्वम्। अन्येच्छा अनधीन इच्छा विषयत्वं यथा सुखभोगः, सुखानां भोगः, सुखानाम् अनुभवः। अत्र सुखभोगः इति यत् प्रयोजनं वर्तते, इदं प्रयोजनम् अन्येच्छा अधीनं नास्ति इति हेतोः अन्येच्छा अनधीन इच्छा विषयत्वं सुखभोगे वर्तते इति हेतोः इदं प्रयोजनं मुख्यं प्रयोजनं भवति। कुतः इत्युक्ते सर्वस्यापि प्राणिनः इच्छायां विषयः भवति सुखभोगः, तदेव मुख्यम्। अतः मुख्यं प्रयोजनं सुखभोगः इत्युक्तम्। अनन्तरं किं नाम आनुषङ्गिकं प्रयोजनम् इत्युक्ते लक्षणादेव भेदः सुष्ठु प्रतीयते। अन्येच्छा अधीन इच्छा विषयत्वं गौणप्रयोजनत्वम् अथवा आनुषङ्गिकप्रयोजनत्वम्। मुख्यप्रयोजने किमुक्तम्? अन्येच्छा अनधीन इच्छा विषयत्वम् इत्युक्तम्। अत्र तु अन्येच्छा अधीन विषयत्वं गौणप्रयोजनत्वम् अथवा आनुषङ्गिकप्रयोजनत्वम्। यथा पूर्वं मुख्यप्रयोजनस्य उदाहरणत्वेन सुखभोगः इत्युक्तम्। स च सुखभोगः कथं सिद्ध्यति इत्युक्ते भोजनशयनादन। भोजनं क्रियते चेत् सुखं लभ्यते, शयनं क्रियते चेत् सुखं लभ्यते इति हेतोः तदधीनत्वात्, सुखभोगस्य अधीनत्वात् इदम् आनुषङ्गिकं प्रयोजनम् इत्येवम् इच्छायाः द्वैविध्यं प्रोक्तम्। आदौ रक्षा, ऊहः, लाघवम्, आगमः, असन्देहः इति यानि प्रयोजनानि, तेषु प्रयोजनेषु पूर्वोक्तं प्रयोजनलक्षणं घटते। नाम अन्येच्छा अनधीन इच्छा विषयत्वम् इति लक्षणं तत्र घटते। प्रकृते यानि आनुषङ्गिकप्रयोजनानि इति ते सुराः इत्यादयः अस्माभिः विचार्यन्ते, एते अंशाः आनुषङ्गिकप्रयोजनविषयलक्षणे समन्वयन्ति। नाम इतरेषां कर्मणामिव व्याकरणाध्ययनस्यापि पूर्वमया उक्तं यत्किञ्चित् कर्म क्रियते चेत् अनेन कर्मणा अथवा अस्याः क्रियायाः आचरणेन मम को लाभः इति चेत् प्रधानभूतः लाभस्तु अयं भवति, द्वितीयोऽपि लाभः अस्ति, स तु आनुषङ्गिकः इत्येवं रीत्या लोके यथा प्रयोजनानां द्वैविध्यं व्याकरणशास्त्रेऽपि एतादृशं प्रयोजनस्य द्वैविध्यम् अङ्गीकर्तव्यम्।
अनेनैव आशयेन महाभाष्ये शङ्का कृता यथा कानि पुनः शब्दानुशासनस्य प्रयोजनानि इति। तत्र समाधानमुक्तम् रक्षोहागम इत्यादिना। तदनन्तरं तत्र प्रोक्तम् इमानि च भूयः शब्दानुशासनस्य प्रयोजनानि इति। इमानि च नाम वक्ष्यमाणानि ते सुराः इत्यादीन्यपि शब्दानुशासनस्य प्रयोजनानि इति यदुक्तम् एतेषामेव गौणप्रयोजनत्वेन व्यवहारः। अत्र आनुषङ्गिकप्रयोजनानि इति एतेषां व्यवहारः। अनु उपसर्गपूर्वकात् षञ्जसङ्गे इत्यस्मात् धातोः भावे इति सूत्रेण घञ् प्रत्यये कृते अनुषञ्ज घञ् तत्र घकारञकारयोः अनुबन्धलोपे चजोः कुघिण्यतो इति सूत्रेण जकारस्य स्थाने कुत्वेन गकारे अनुषङ्गः इति शब्दः सिद्ध्यति। नाम अनुषङ्गशब्दार्थः कः इति चेत् अन्यप्रयोजनोद्देशेन प्रवृत्तौ इतरस्यापि प्रयोजनस्य सिद्धिः इति। नाम कस्यचित् लक्ष्यस्य साधनार्थं कश्चित् मनुष्यः तत्कर्मणि प्रवृत्तः अकस्मात् अथवा अतर्कितः अन्योपि लाभः यत्र लभ्येत अथवा लभ्यतेव सः अनुषङ्गः इति। इदं लक्षणं भवति अनुषङ्गशब्दस्य अन्यप्रयोजनोद्देशेन प्रवृत्तौ इतरस्यापि प्रयोजनस्य सिद्धिः इति। इदमेव आभाणकं वर्तते यथा एका क्रिया द्व्यर्थकरी बभूव इत्यपि लोके श्रूयते। नाम एकस्यां क्रियायां प्रवृत्तः यः मानुषः तया क्रियया यत् प्राप्तव्यं तत् प्राप्तवान् तेन साकम् अन्यदपि प्रयोजनं प्राप्तवान् चेत् तस्य प्रयोजनस्य अनुषङ्गः इति व्यवहारः। अत्र लौकिकदृष्टान्तः भिक्षामठ गाञ्च आनय इति। कश्चन भिक्षुकः भिक्षाटनार्थं गृहमेकं गतवान्। तत्र भिक्षा दत्ता तया गृहिण्या। तेषां गृहे प्रायः दिनद्वयादारभ्य गौः या आसीत् सा अन्यत्र गता न दृष्टा। सा गृहिणी वदति भिक्षुकस्य सकाशे, भोः त्वं भिक्षार्थं सर्वत्र अटसि किल, तस्मिन् समये यद्यस्माकं गौः दृश्येत किञ्चित् अस्मभ्यं सूचनीयम् इति। किन्तु भिक्षाटनम् इति यद्वर्तते तदेव भवतः प्रधानं कर्म। तावता भिक्षाटनं त्यक्त्वा केवलं गवान्वेषणं कर्तव्यमिति नार्थः। भिक्षाटनार्थमेव गच्छ। तस्मिन् समये यदि गौः लभ्यते चेदपि सूच्यताम् इति। अत्र भिक्षाटनस्यैव प्राधान्यं। गवानयनं तु आनुषङ्गिकम् अथवा अप्रधानम् अथवा गौणम् इति वक्तुं शक्यते। एतावत् आनुषङ्गिकं नाम प्रासङ्गिकम् इत्यर्थः। प्रसङ्गात् यत् लब्धं तत् प्रासङ्गिकम्। अत्र कश्चन प्रश्नः भवति यथा आद्यानां पञ्चानां रक्षादीनां मुख्यप्रयोजनत्वम् उक्तम्। ते सुराः इत्यादीनां वक्ष्यमाणाञ्च आनुषङ्गिकप्रयोजनत्वम् उक्तम्। तत्र तेषाम् आद्यानां प्रयोजनानां मुख्यत्वबोधने किं प्रमाणम् इति। नाम तस्य प्रष्टुः आशयः भवति तान्येव रक्षोहादीनि आनुषङ्गिकानि प्रयोजनानि भवन्तु। ते सुराः इत्यादि 13 प्रयोजनानि यानि वर्ण्यन्ते
इमान्येव मुख्यप्रयोजनानि भवन्तु इति कुतः न वक्तुं शक्यते इति प्रश्नः। तत्र समाधानम् एवं वक्तुं शक्यते, भगवता भाष्यकृता आदौ रक्षादीनां प्रसङ्गः कृतः इति हेतोः आदौ कथितत्वात् तेषामेव मुख्यत्वं, तदनु ततः पश्चात् कथितत्वात् ते सुराः इत्यादीनां गौणप्रयोजनत्वम् इति। अतएव अंतरंगत्वात् रक्षादीनामेव मुख्यप्रयोजनत्वम्। किंच कथं तेषाम् अंतरंगत्वं, रक्षादीनां कथम् अंतरंगप्रयोजनत्वम् इति चेत् पदपदार्थज्ञानमात्राधीनत्वेन तेषां मुख्यप्रयोजनत्वम्। ते सुराः इत्यादीनि प्रयोजनानि त्रयोदश यानि सन्ति आनुषङ्गिकानि, तत्र साधुशब्द अपशब्द प्रयोगेण जायमानः यः प्रत्यवायः वर्तते तद्विषयः विचारः क्रियते इति हेतोः एतेषाम् आनुषङ्गिकत्वम्। नाम व्याकरणशास्त्रस्य प्रधानलक्ष्यं किम् इत्युक्ते पदपदार्थावगमः, तदेव मुख्यं प्रयोजनं। तत्र तेषां प्रयोजनानां कथन अवसरे प्रसङ्गात् साधुशब्दप्रयोगे को लाभः, असाधुशब्दप्रयोगे कः प्रत्यवायः इति विचारीति हेतोः एतेषाम् आनुषङ्गिकत्वं त्रयोदशानाम् इति। इमानि च भूयः शब्दानुशासनस्य प्रयोजनानि इति। इमानि इत्युक्ते वक्ष्यमाणानि इत्यर्थः। अत्र इमानि च भूयः इत्युक्तम्। भूयः नाम किम् इत्युक्ते पुरुहं पुरुभूयिष्ठं स्फिरं भूयश्च भूरि च इति कोशानुसारेण भूयस् इति शब्दः सकारान्तः त्रिलिङ्गः अस्ति। यथा भूयान् भूयांसौ भूयांसः सकारान्तः पुंलिङ्गः। स्त्रीलिङ्गे भूयसी भूयस्यौ भूयस्यः। नपुंसकलिङ्गे भूयः भूयसी भूयांसी इति सकारान्तः त्रिलिङ्गः भूयशब्दः कश्चन वर्तते। प्रकृते तु, प्रकृते नाम इमानि च भूयः शब्दानुशासनस्य प्रयोजनानि इति वाक्ये तु पुनः इत्यस्मिन् अर्थे सकारान्तम् अव्ययमिदं भूयः इत्युक्ते पुनः इत्यर्थः। भूयः इति शब्दस्य पुनः इत्यस्मिन् अर्थे कुत्रापि प्रयोगः अस्ति वा इति चेत् विष्णुपुराणे श्रूयते यथा यच्चोक्तं यच्च नैवोक्तं मयात्र परमेश्वर तत्सर्वं त्वं नमस्तुभ्यं भूयो भूयो नमो नमः इत्येवं रीत्या शिवम् उद्दिश्य, परमशिवम् उद्दिश्य अयं श्लोकः उक्तः। कथं? हे परमेश्वर, भवतः विषये बहूक्तं मया, यच्च उक्तं यच्च नैवोक्तं मया अत्र परमेश्वर। केचन विषयाः भवत्सम्बद्धाः मया उक्ताः, केचन नोक्ताश्च। तत्सर्वं त्वमेव, उक्तो वा अनुक्तो वा सर्वमपि त्वमेव इति। अतः तव कृते भूयो भूयः पुनः पुनः नमांसि इत्यस्मिन् अर्थे विष्णुपुराणं भूयः इति शब्दस्य पुनः इत्यस्मिन् अर्थे प्रमाणं भवति। कैयटेऽपि भूयः पुनरित्यर्थः इत्येव अर्थः वर्णितः। अतएव किङिति च इति सूत्रभाष्ये उपधारोरवीत्यर्थं तन्निमित्तग्रहणं नाम एकं वार्तिकं प्रणीतं किङिचित् सूत्रे भाष्ये।
కింగితి ప్రతిషేధే తన్నిమిత్తగ్రహణం ఇతి. కిం ప్రయోజనం అస్య వార్తికస్య ఇత్యుక్తే సమాహితం యథా ఉపధార్థం రోరవి ఇత్యర్థం చ కింగితి చ ఇత్యత్ర కింగిన్ నిమిత్తే కింగిత్ ప్రత్యయే నిమిత్తే ఏకగుణవృద్ధి నస్తః ఇత్యేవం రీత్యా వక్తవ్యం ఇది వార్తికస్య ప్రయోజనద్వయం ఉక్తం. ఉపధార్థం వార్తికమావశ్యకం రోరవీతి లక్ష్య సాధనార్థం చ ఇదం వార్తికం ఆవశ్యకం ఇత్యుక్త్వా తదనంతరం తత్ర ఉక్తం ఇమాని చ భూయః తన్నిమిత్తగ్రహణస్య ప్రయోజనాని తత్రాపి భూయః ఇత్యుక్తే పునః ఇత్యేవ అర్థః. ఏవం స్థితే ఇమాని చ భూయః శబ్దానుశాసనస్య ప్రయోజనాని ఇత్యుక్తం. అత్ర ప్రయోజనాని నామ ప్రవర్తకాని వాక్యాని ఇత్యర్థః. నామ తే సురాః ఇతి యాని ప్రయోజనాని ఆనుషంగిక ప్రయోజనాని ప్రాయః తేషు బహుత్ర శ్రుత్యా ప్రతిపాదితాని వాక్యానేవ తత్ర దృశ్యంతే. సంప్రతి ఏకైకస్యాపి ఆనుషంగిక ప్రయోజనస్య విచారः క్రియతే. ఆద్యం ఆనుషంగిక ప్రయోజనం తే సురాః. తే సురా హేలయో హేలయిది కుర్వంతః పరా బభూవుః ఇది బ్రాహ్మణ వాక్యం. అపశబ్ద ప్రయోగస్య నిందాబోధకం ఇదం బ్రాహ్మణ వాక్యం. అత్ర మహాభాష్యే తే సురాః ఇత్యారభ్య ఏష యదపశబ్దః ఇది పర్యంతం బ్రాహ్మణ వాక్యం. అత్ర తే అసురాః ఇది వర్తతే. అసురాః నామ కశ్యప ప్రజాపత్యోః కశ్యప ప్రజాపతేః పత్ని దితిః తయోర్ద్వయోః సంతతిః అసురాః ఇది వ్యవహ్రియతే. కథం అసురా దైత్యదైతే యదనుజేంద్ర అరిదానవాః శుక్రశిష్యాదితుసుతా పూర్వదేవా సురద్విషః ఇది. ఏతావత అసురాః ఇత్యుక్తే దితి కశ్యప ప్రజాపత్యోః యా సంతతిః భవతి తత్సంతతేః ఇదం నామ. అత్ర కస్మింశ్చిత్ క్రతౌ అసురైః హే అరయః ఇతి ప్రయోక్తవ్యే. హే అలయః హే అలయః ఇది ప్రయుక్తం. అత్ర అస్మిన్ ప్రయోగే దోషత్రయం వర్తతే. కిం తద్దోషత్రయం ఇత్యుక్తే హైహే ప్రయోగే హైహయోః ఇది సూత్రేణ ప్లుతః ఉక్తః. యథా హే రామ రామహై ఇది. ఏవం స్థితే ప్లుతాత్ పరం యది అజ్ వర్తతే చేత్ ప్లుత ప్రగృహ్య అచనిత్యం ఇది సూత్రేణ ప్రకృతిభావః క్రియతే సర్వత్రాపి. ప్లుత సంజ్ఞాయాః ఇదం ప్రయోజనం. ఏవం స్థితే హే అరయః ఇత్యత్ర ఏతత్ సూత్రానుసారేణ ప్లుతః యః అస్తి ప్లుతే సతి వస్తుతః అత్ర ప్రకృతిభావः కర్తవ్యः ఆసీత్. సహ న కృతః ప్రకృతిభావः న కృతः. కించ హే అరయః ఇతి రేఫే ప్రయోక్తవ్యే లకారः ప్రయుక్తः హే అలయః ఇతి. కించ సచ ప్రకృతిభావः వస్తుతః నిత్యవీప్సయోః ఇది సూత్రానుసారేణ భుక్త్వా భుక్త్వా వృక్షం వృక్షం సించతి ఇత్యత్ర ఇవ పదస్య ద్విత్వం కర్తవ్యమాసీత్. కథం ఇత్యుక్తే వృక్షం వృక్షం సించతి. వృక్షం ఇది పదస్య ద్విత్వం. భుక్త్వా భుక్త్వా వ్రజతి. భుక్త్వా ఇది పదస్య ద్విత్వం.
हेलयो हेलयितु कुर्वन्तः परा बभूव इत्यत्र तु हेलयः इति वाक्यं वाक्यस्य द्वित्वं कृतं पदद्वित्वं न कृतम् इत्येवं रीत्या त्रयः दोषाः अस्मिन् वाक्ये सन्ति. अतः हेलयो हेलय इति कुर्वन्तः इति वर्तते. इति नाम इत्येवं रीत्या कुर्वन्तः प्रयोगं कुर्वन्तः इत्युक्ते अपशब्द प्रयोगं कुर्वन्तः परा बभूवुः असुराः नाम पराभवं प्राप्तवन्तः इत्यर्थः. अत्र परा उपसर्गपूर्वक भूधातोः लिट् लकारे प्रथम पुरुष बहुवचने परा बभूवुः इति. तस्मात् ब्राह्मणेन न म्लेच्छितवै नापभाषितवै इति भाष्यकाराणां वचनं. तस्मात् इत्युक्ते अपशब्द प्रयोगेण असुराः पराभूताः इति कारणेन ब्राह्मणेन इत्युक्ते वेदविदा न म्लेच्छितवै इत्युक्ते न म्लेच्छितव्यं तस्य विवरणं वर्तते न अपभाषितवै अपभाषणं नाम असाधु शब्द प्रयोगः न प्रयोक्तव्यः इति. अत्र म्लेच्छितवै इत्यत्र कृत्यार्थे तवै केन्यत्वनः इति सूत्रं वैदिक प्रकरण पठितं सूत्रम्. अनेन सूत्रेण भावार्थे कर्मार्थे च चत्वारः प्रत्ययाः विहिताः धातोः परत्वेन यथा तवै केन केन्य त्वन् इति ते प्रत्ययः. यथा प्रकृते म्लेच्छितवै इत्यत्रापि म्लेच्छ धातोः प्रकृतसूत्रेण तवै प्रत्यये आर्धधातुक संज्ञाम् आदाय आर्धातुकं शेषः इति आर्धधातुक सिड्वलादि सूत्रेण इडागमे कृते म्लेच्छितवै इति जातम्. प्रकृते म्लेच्छ अपशब्दे इत्यत्र तवै प्रत्ययः कृतः न म्लेच्छितवै इत्युक्ते न अपभाषणीयम् इत्यर्थः. अत्र ह वै इति द्वौ शब्दौ स्तः ब्राह्मणवाक्ये. हस्यात् संबोधने पादपूर्णे च विनिग्रहे नियोगे च क्षिपायां स्यात् कुत्सायामपि दृश्यते इति मेदिनीकोशवचनानुसारेण ह इत्युक्ते अवधारणार्थकः शब्दः सः. एवमेव वै इति शब्दस्य कोशः स्युरेवन्तु पुनर्वै वेत्यवधारणवाचकाः. एवं तु पुनः वै वा इत्येव एते शब्दाः अपि अवधारणार्थकाः इत्युक्तम्. एतावता वै शब्दोऽपि अवधारणार्थकः ह शब्दः वै शब्दश्च एतौ द्वौ अपि अवधारणार्थकौ. तथा च निर्बद्धं सुबद्धं भवति इति न्यायेन अपशब्दस्य प्रयोगः निश्चयेन न कर्तव्यः इत्यर्थः अत्र लभ्यते. अत्र किञ्चित् निवेद्यते. कृदन्त प्रकरणे परौ भवो अवज्ञाने इति सूत्रं वर्तते. तेन सूत्रेण घै प्रत्ययः विहितः. यथा परिभावः परि उपसर्गपूर्वक भूधातोः घै प्रत्यये कृते अचोगणि सूत्रेण वृद्धौ कृतायां परिभावः इति वर्तते. विकल्पेन अयं घै प्रत्ययः. पक्षे रूदोरप् इति सूत्रेण अप् प्रत्यये सति भूधातोः ऊकारस्य गुणः ओकारः अवादेशस्य प्रवर्तते. तेन परिभवः परिभावः परिभवः इति समानार्थकौ. अरादरः परिभवः परिभावस्तिरस्क्रिया इत्यमरकोशः नाम तिरस्कारः इत्यर्थः. तथा च परौ भुवः वस्तुतः परि उपसर्गपूर्वक भूधातोः अर्थः भवति तिरस्कारः इत्यर्थः. पुनः अस्मिन् सूत्रे अवज्ञाने इति पदम् अनावश्यकम्. यतोहि परिपूर्वक भूधातुः अवज्ञाने तिरस्कारे एव अर्थे वर्तते. पुनः अवज्ञाने इति पदं किमर्थम् इति चेत् इदं पदम् अस्मिन् सूत्रे नाम परौ भवो अवज्ञाने
इति सूत्रे अवज्ञाने इति पदं व्यर्थं सत् वैयाकरणानां तदितरेषाञ्च मुख्यः कश्चन सिद्धान्तः वर्तते धातूनाम् अनेकार्थत्वम् इति। तस्य सिद्धान्तस्य इदं वचनं प्रमाणं भवति। अत एव मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च इत्यत्र परिभाव्य इत्यत्र अर्थद्वयम् उक्तम्। परिभाव्य इत्युक्ते तिरस्कृत्य, नाम पूर्वं ये ये प्राचीनाः तेषां वचनानि तिरस्कृत्य, एवं परिभाव्य इत्युक्ते सम्यक् आलोच्य इत्यर्थोऽपि तत्र उक्तः। अतः धातूनाम् अनेकार्थत्वम् अत्र प्रकटीक्रियते। एवं स्थिते धातूनाम् अनेकार्थत्वम् अस्ति इत्येव प्रकृते न म्लेच्छतवै इत्यत्र म्लेच्छ अपशब्देति धातुः, किन्तु प्रकृते तु म्लेच्छ धातुः निन्दा इत्यर्थः। नाम निन्द्यते इदम्। निन्दा नाम इत्युक्ते शास्त्रबोधितक्रमापेक्षया विपरीतोच्चारणेन पापसाधनत्वं निन्दा। नाम शास्त्रे बोधितः यः क्रमः तत् क्रमम् उल्लङ्घ्य विपरीततया उच्चारणं क्रियते चेत् यत् पापं तस्य पापस्य साधनम् इत्यर्थः। अतः म्लेच्छामा भूमा इत्यस्य म्लेच्छामा भूमा इत्यध्येयं व्याकरणम् इत्यत्र म्लेच्छामा भूमा इत्युक्ते निन्द्याः मा भवेम इत्यर्थः। एवं स्थिते हेलयो हेलयित कुर्वन्तः परा बभूः इत्यस्य स्थाने माध्यन्दिनानां शतपथ ब्राह्मणे किञ्चित् पाठान्तरं दृश्यते। यथा हेलवो हेलव इति वदन्तः इति। एवमेव तस्मात् ब्राह्मणो न म्लेच्छेत् इत्यपि किञ्चित् तत्र पाठभेदः वर्तते। अतः आनुषङ्गिकप्रयोजनेषु तेसुराः इति प्रयोजनम् एतावता वर्णितम्। नाम असुरैः हे अरयः इत्येवं रीत्या प्रयोक्तव्ये। पूर्वं दोषत्रयमुक्तम्। अपशब्दप्रयोगेण कारणेन तेषां पराजयः जातः इति हेतोः अस्माभिः कदापि अपशब्दप्रयोगः न कर्तव्यः इति अस्य प्रयोजनस्य विवरणम्। द्वितीयं प्रयोजनम् आनुषङ्गिकप्रयोजनं दुष्टशब्दः। अत्र दुषवैकृत्ये इति धातुः। तस्मात् निष्ठा इति सूत्रेण क्तप्रत्यये तकारस्य स्थाने ष्टुनाष्टु इति सूत्रेण ष्टुत्वेन टकारादेशं कृत्य दुष्टः इत्युक्ते वैकृत्यम्। यतोहि दुषवैकृत्ये इत्यस्मात् अयं निष्पन्नः। वैकृत्यं विकृतिः, वैकृत्यं विकृतिः। दुष्टशब्दः इत्युक्ते विकृतः शब्दः। नाम ईषद् अत्र क्लेशो नास्ति। वैकृत्यार्थकात् दुषधातोः तप्रत्यये कृते अयं निष्पन्नः इत्युक्ते विकृतः शब्दः, दुष्टशब्दः न विकृतः शब्दः इत्यर्थः। अत्र दुष्टशब्दस्वरतो वर्णतो वा मिथ्या प्रयुक्तो रतमर्थमाः स वाग्वज्रो यजमानं भिनस्ते यथेन्द्रशत्रुस्वरतोपराधात् इति भाष्यकाराणां वचनम्। दुष्टः शब्दः इत्यस्य पूर्वं विवरणं कृतं। विकृतः इत्यर्थः। विकृतत्वं कथम् इत्युक्ते भाष्यकारैः उक्तं स्वरतः वर्णतो वा। स्वरतः इत्यत्र स्वरशब्दात्, वर्णतः इत्यत्र वर्णशब्दात् च आद्यादिभ्यो उपसङ्ख्यानम् इति वार्तिकेन तसि प्रत्ययः कृतः। सार्वविभक्तिकस्तसिः इति तस्य व्यवहारः। नाम तृतीया विभक्त्यर्थः अत्र वक्तव्यः। तथा च स्वरेण दुष्टः शब्दः अथवा वर्णेन दुष्टः शब्दः इत्यर्थः आगतः। अयं शब्दः मिथ्या प्रयुक्तः इत्युक्ते यस्य अर्थस्य प्रतिपादनाय यः शब्दः प्रयुक्तः तस्मात् शब्दात् विपरीतः अर्थः आयाति चेत् स एव भवति। नाम स्वरदोषेण कारणेन वा वर्णदोषकारणेन वा अन्यथा अर्थः आयाति चेत् स एव मिथ्या प्रयुक्तः सः शब्दः।
तम अर्थम इत्युक्ते अभिमतम अर्थं नाह न ब्रवीति। नाम अभिमतः यः अर्थः सः नागतः। कुतः इत्युक्ते यः शब्दः अनेन प्रयोक्तव्यः आसीत् स तु न प्रयुक्तः। मिथ्या प्रयुक्तः इत्युक्ते अन्यः अपशब्दः प्रयुक्तः हेतोः अनेन यः अर्थः इष्टः सः अर्थः तस्मात् शब्दात् कथञ्चिदपि नायाति। मृषा मिथ्या तु वितथे। मिथ्या नाम असत्यम् अनृतं मृषा इत्यर्थः। सांख्याः वदन्ति यत् असत् भासमानं तन्मिथ्या स्वाप्नगजादिवत्। अविद्यमानं यद् भासते तदेव मिथ्या यथा स्वाप्नगजादिवत्। स्वप्ने गजः दृष्टश्चेत् प्रत्यक्षतस्तु सः न दृष्टः, जागरूकदशायां न दृष्टः, तदेव अत्र मिथ्या इत्युच्यते इति। एवञ्च यस्य अर्थस्य प्रतिपादनाय यः शब्दः प्रयोक्तव्यः आसीत् सः न प्रयुज्यते, अन्यः शब्दः प्रयुज्यते चेत् सः मिथ्या प्रयुक्तः सन् विपरीतार्थं गमयति इति। अत्र यजमानं भिनस्ति इत्युक्तम्। यजमानम् इत्युक्ते अध्वरे आदेष्टारम् इत्यर्थः। यज देवपूजा संगतिकरणदानेषु इत्यस्मात् धातोः पूङ्यजो शानन् इति सूत्रेण शानन् प्रत्यये कृते यजमान शब्दः सिद्ध्यति। हिनस्ति नाम हिंस्याद् इत्यर्थः। अत्र हिनस्ति इति नायं लडन्तः प्रयोगः, किन्तु लिङर्थे लेट् इति लेडन्तोऽयं प्रयोगः। अत्र दृष्टान्तः दत्तः यथा यथेन्द्रशत्रुस्वरतोपराधात् इति। नाम दुष्टशब्दः यदि स्वरेण वा वर्णेन वा दुष्टः शब्दः प्रयुज्यते चेत् प्रत्यवायः भवति। तत्र दृष्टान्तः उक्त यथेन्द्रशत्रुस्वरतोपराधात्। इन्द्रशत्रुः इत्युक्ते इन्द्रशत्रुः इति शब्दः स्वरतः इत्युक्ते स्वरेण कृतात् अपराधात् दोषात् यजमानं हिंसितवान् इति। नाम इदमत्र अस्माभिर्ज्ञातव्यम्। अध्वर्युः यागम् आचरति, तेन यजमानस्य अवश्यं धर्मोत्पत्तिः भवति, किन्तु स एव अध्वर्युः तस्मिन् यागे अपशब्दं प्रयुङ्क्ते चेत् अवश्यं यजमानस्य प्रत्यवायोऽप्यायाति। यथा साधुशब्दप्रयोगेण धर्मोत्पत्तिः यजमानस्य, एवं ऋत्विजा अपशब्दः प्रयुज्यते चेत् यजमानस्य प्रत्ययोऽपि भवति। अत्र कथा एवं वर्तते। त्वष्टा प्रजापतिर्ह्यासीत् देवश्रेष्ठो महातपः सपुत्रं वै त्रिशरसम् इन्द्रद्रोहात् किला सृजतु इति महाभारतम्। नाम त्वष्टा इति कश्चन प्रजापतिः, तस्य पुत्रः विश्वरूपः इति। स तु यागेषु स्वीक्रियमाणं हविः स्वयं भुञ्जानः इतरेभ्योऽपि असुरेभ्यः ददाति स्म। तत् असहमानः इन्द्रः तस्य शिरः चिच्छेद। अनेन कोपेन कुपितः तस्य पिता त्वष्टा इन्द्रं संहर्तुं कञ्चन यागमारब्धवान्। तस्मिन् यागे इन्द्रशत्रुवर्धस्व इति मन्त्रः ऊहितः। इन्द्रस्य शमयिता भव इत्यर्थे समासस्य इति सूत्रेण शत्रुशब्दः अन्तोदात्तः उच्चारणीयः, किन्तु भिन्नः स्वरः उच्चारितः। स च ग्रामादीनाञ्च इति फिट् सूत्रेण आद्युदात्तः। तेन शत्रुशब्देन इन्द्रशब्दस्य समासे बहुव्रीहौ प्रकृत्या पूर्वपदम् इति सूत्रेण समासे आद्युदात्तः। नाम अन्तोदात्ते स्वरे उच्चारणीये सति आद्युदात्तस्वरः उच्चार्यते इति हेतोः स्वरदोषेण कारणेन अर्थान्तरम् आगतं। तेन इन्द्रः एव वृत्रासुरस्य संहर्ता सञ्जातः। एवञ्च स्वरेण कारणेन विपरीतार्थः सञ्जात इति हेतोः
దుష్టశబ్దప్రయోగ వారణాయ వ్యాకరణశాస్త్రమవశ్యమధ్యేయం ఇది. అత్ర శతపథ బ్రాహ్మణం అథ యదబ్రవీత్ ఇంద్రశత్రువర్ధస్వేతి తస్మాదు హైనమింద్ర ఏవ జఘాన అథ యద్ధ శశ్వత్ అవక్ష్యత్ ఇంద్రస్య శత్రువర్ధస్వేతి శశ్వదుహ స ఇంద్రమేవాహనిష్యత్. అత్ర సాయణ భాష్యం సహ త్వష్ట గ్రహ ప్రవార సమయే ఇంద్రశత్రుః ఇతి పూర్వపదస్య ఆద్యుదాత్తతయా ఇంద్రః శత్రుః యస్యేది బహువ్రీహి సమాసం కృత్వా మంత్రం ప్రయుక్తవాన్ అతః తం ఇంద్రః జఘాన. యది అసౌ అంతోదాత్తతయా అథవా తత్పురుష సమాసేన అథవా వ్యస్త నిర్దేశేన వా బ్రూయాత్ తదా నిశ్చితమేవ సహ మంత్రః ఇంద్రం హన్యాత్. కింటు ఏతేషు త్రిషు కిమపి న కృతం. అంతోదాత్తస్వరః కర్తవ్యః సహ న కృతః, తత్పురుష సమాసః కర్తవ్యః సోపి న కృతః, వ్యస్త నిర్దేశో వా కర్తవ్యః ఆసీత్ ఏతత్ త్రితయమపి న కృతమితి హేతోః తస్య సంకల్పః న ఫలితః కింటు విపరీతం ఫలమాగతం. స్వరతోపరాధాత్ అపరాధో నామ దోషః ఇత్యర్థః. అపరాధః ద్వాత్రింశద్విధః ఇది వరాహ పురాణం బ్రవీతి. తేషు ద్వాత్రింశత్ అపరాధేషు మిథ్యాప్రయోగః ఇత్యపి మిథ్యాభాషణం అథవా మిథ్యాప్రయోగः ఇత్యపి అన్యతమః దోషः ఇతి. అతః న కోపి యజమానః అవైయాకరణం ఋత్విజం వృణయాత్. కుతః ఇత్యుక్తే ఇంద్రశత్రువర్ధస్వ ఇత్యత్ర విపరీతస్వరేణ ఉచ్చారణే కారణం కిమిత్యుక్తే వ్యాకరణశాస్త్రజ్ఞాన అభావః. అతః న కోపి యజమానః తస్య తస్య యాగే అవైయాకరణం నహి వృణయాత్ ఇత్యర్థః ఆయాతి. అనయా రీత్యా త్రయోదశసు ఆనుషంగిక ప్రయోజనేషు ద్వితీయం ప్రయోజనం దుష్టః శబ్దః ఇది విచారితం. యదధీతమవిజ్ఞాతం నిగదేనైవ శబ్ద్యతే అనజ్ఞావివ శుష్కైధో నతజ్వలతి కర్హిచిత్ ఇది భాష్యకారాణం వచనం. అధీతం అధి ఉపసర్గపూర్వక ఇంగ్ అధ్యేనిత్యస్మాత్ ధాతోః కర్మణి ప్రత్యయకృత్ అధీతం. ఏవం అవిజ్ఞాతం వి ఉపసర్గపూర్వక జ్ఞావబోధన ఇత్యస్మాత్ ధాతోః నిష్ఠాక్త ప్రత్యయకృతే విజ్ఞాతం న విజ్ఞాతం అవిజ్ఞాతం నామ అవిదితం ఇత్యర్థః. ఏవం నిగదితం ని ఉపసర్గపూర్వక ధాతోః ఉక్త ప్రత్యయే నిగదితం ఇది భవతి నామ భాషణం ఇత్యర్థः. యదధీతం అవిజ్ఞాతం నిగదేనైవ శబ్ద్యతే తస్య అర్థస్తు న జ్ఞాతః తద్వ్యర్థం భవతి ఇత్యర్థः. శాస్త్రాధ్యయనే కురుతేపి అధీతస్య శాస్త్రస్య అర్థజ్ఞానాభావే తదధ్యయనం నిష్ఫలమేవ ఇత్యర్థः. అత్ర దృష్టాంతః దత్తః యథా అనజ్ఞావివ శుష్కైధో నతజ్వలతి కర్హిచిత్. నామ అగ్నౌ అనజ్ఞావివ ఇత్యుక్తే అగ్నిః యత్ర నాస్తి నామ జలప్రదేశः వర్తతే. తత్ర జలప్రదేశే శుష్కమపి ఏధః శుష్కమపి కాష్టం న జ్వలతి. కుతః ఇత్యుక్తే అగ్నిః అస్తి చేత్ తత్ కాష్టం తత్ ఏధః జ్వలతి. అగ్నిరభావే జలప్రదేశే తు న జ్వలతి. అత్ర ఏధతే ఇతి ఏధః కాష్టం ఏధవృద్ధౌ ఇత్యస్మాత్ ధాతోః సర్వధాతుభ్యో అసున్ ఇత్యుణాది సూత్రేణ అసున్ ప్రత్యయకృతే అయం ఏధస్ శబ్దః నిష్పద్యతే. ఏధ ఇది శబ్దः ద్వివిధः వర్తతే. ఏధః ఏధౌ ఏధాః తకారాంతః పుంలింగः. ఏధ ఏధసి ఏధాంసి ఇతి సాంతః క్లీబే చ వర్తతే. కాష్టం దార్వింధనం త్వేధ ఇధ్వమేధः సమిస్త్రియాం ఇత్యమరకోశः. అతయేవ భగవద్గీతాయాం శ్రూయతే యథా యథైధాం సమిద్ధోగ్నిః భస్మసాత్ కురుతే అర్జున జ్ఞానాగ్ని సర్వకర్మాణి భస్మసాత్ కురుతే తథా. ఏధాంసి నామ సమిద్ధః అగ్నిః నామ సమ్యక్ జ్వలితః అగ్నిః
ఏధాంసి కాష్ఠాని యథా భస్మసాత్ కురుతే తద్వత్ జ్ఞాన అగ్నిః సర్వాణి కర్మాణి భస్మసాత్ కురుతే ఇది. అత్ర ఏతావత్ ఏధः నామ కాష్ఠం ఇత్యర్థः ఇత్యత్ర ఇదముదాహరణం ప్రోక్తం. అత్ర శుష్కైధः ఇత్యత్ర శుష్కంచ తత్ ఏధశ్చ శుష్కైధः ఇది కర్మధారే సమాసः. ఏతావత అనగ్నౌ ఇత్యుక్తే జలప్రదేశే యథా కాష్ఠం న జ్వలతి న ప్రకాశతే తద్వత్ ఇత్యర్థः. కదా ఇత్యుక్తే ఉక్తం తత్ర ఏవం స్థితే న తజ్వలతి కర్హి చిత్ ఇది ప్రయోగः వర్తతే. కర్హి ఇది శబ్దः కదా ఇత్యస్మిన్నర్థే నిష్పన్నः. కథం ఇత్యుక్తే అనద్యతనే రిల్ అన్యతరస్యాం ఇది సూత్రం. రిహిల్ ప్రత్యయः విధీయతే కిం శబ్దాత్ తథా చ కిం రిహిల్ ఇది స్థితే ప్రాగ్దిశో విభక్తిః ఇత్యేకం సూత్రం. తేన సూత్రేణ రిహిల్ ప్రత్యయస్య విభక్తి సంజ్ఞా వర్తతే. వ్యాకరణశాస్త్రే విభక్తి సంజ్ఞా విధాయకం సూత్రద్వయం. యథా విభక్తిశ్చ సుప్తింగ విభక్తి సంజ్ఞౌ స్తః ఇతి సుపాం తింగాంచ విభక్తి సంజ్ఞా ఉక్త. ఏవమేవ తద్ధిత ప్రకరణే తసిలాదీనాం ప్రత్యయానామపి విభక్తి సంజ్ఞా విధాయకం వర్తతే యథా ప్రాగ్దిశో విభక్తిః ఇతి. ఏతావత రిహిల్ ప్రత్యయः విభక్తి సంజ్ఞకः యదా భవతి కిం శబ్దస్య స్థానే కిమః కస్యాద్ విభక్తౌ కిం శబ్దస్య స్థానే క ఆదేశే కృతే కర్హి ఇది శబ్దः నిష్పన్నः భవతి. కర్హి నామ కదా ఇత్యర్థः. తేన చిత్ ఇది అవ్యయం యోజితం. కదాచిత్ ఇత్యుక్తే న కదాచిత్ ఇత్యర్థः. నామ జలప్రదేశే అగ్నిః నాస్తి, జలప్రదేశే శుష్కం కాష్ఠం స్థాప్యతే చేత్ న కదాపి యథా జ్వలతి నామ కదాపి యథా న జ్వలతి తద్రీత్యా బహు అధ్యయనే కృతేపి తస్య అర్థజ్ఞానం న భవతి చేత్ తత్ అధ్యయనం నిష్ఫలమేవ ఇత్యర్థः. తస్మాత్ అనర్థకం మాధిగీష్మహి ఇత్యధ్యేయం వ్యాకరణం ఇది. తస్మాత్ ఇత్యుక్తే ఉక్త హేతోః నామ ఉక్త ప్రమాణాత్. అనర్థకం ఇత్యుక్తే అర్థజ్ఞానరహితం. మా అధిగీష్మహి అధ్యయనం మా కుర్యామ ఇత్యర్థः. అతయ ఉక్తం అయమేవ అర్థः నిరుక్తశాస్త్రే ఉక్తः. యథా స్థాణురయం భారహారః కిలాభూత్ అధీత్య వేదం న విజానాతి యోర్థం సోర్థజ్ఞ ఇత్ సకలం భద్రమశ్నుతే నాకమేది జ్ఞాన విధూత పాప్మా ఇది. స్థాణుః ఇది శబ్దస్య అత్ర ప్రకృతే నిరుక్తవాక్యే అర్థः అస్తి వృక్షः ఇది. వృక్షः పత్ర పుష్ప ఫలానాం ధారణ మాత్రేణైవ సంబధ్యతే తజ్జనితైః గంధరస రూపాదిభిః న సంబధ్యతే. తద్వతేవ అర్థ అనభిజ్ఞః అధ్యేత వేదగ్రంథస్య భారం వహతి కేవలం నో వేదః మయా అధీతః ఇది సర్వత్ర సహ వక్తుం శక్నోతి. వేదగ్రంథాః అధీతాశ్చ కింటు పశ్యంతు స్థాణుః అయం భారహారః కిలాభూత్ అధీత్య వేదం న విజానాతి యోర్థం. యః వేదం అధీత్యాపి అర్థం న విజానాతి చేత్ తస్య శ్రమః అధ్యయనరూపः శ్రమః వ్యర్థ ఏవ. కించ యః అర్థం సుష్ఠు జానాతి చేత్ అధీతస్య వేదస్య సః ఇత్ అస్మిన్ లోకే సకలం భద్రమశ్నుతే ఇత్యుక్తే సకలానిపి కళ్యాణాని సకలానిపి శుభాని సహ అవాప్నోతి ఇహలోకే తావదేవన నాకమేతి స్వర్గలోకోపి ప్రాప్నోతి కదా మృత్యోరనంతరం. కథం ఇత్యుక్తే
ಜ್ಞಾನವಿಧೂತ ಪಾಪ್ಮಾಸನ್. ನಾಮ ಅಧ್ಯಯನಾದನಂತರಂ ಯತ್ ಜ್ಞಾನಂ ತಸ್ಯ ಜಾತಂ ತೇನ ಜ್ಞಾನೇನ ಸರ್ವಾಣಿ ಪಾಪಾನ್ ದೂರೀಕೃತ್ಯ ಶುದ್ಧಃ ಭೂತ್ವಾ ಇಹಲೋಕೆ ಸುಖಾನಿ ಅನುಭವತಿ ಪರಲೋಕಂಚ ಗಚ್ಚತಿ ಇತಿ. ಅತಃ ಅಧೀತಸ್ಯ ಶಾಸ್ತ್ರಸ್ಯ ಅರ್ಥಜ್ಞಾನಾಯ ವ್ಯಾಕರಣಶಾಸ್ತ್ರಂ ಅವಶ್ಯಂ ಅಧ್ಯೇತವ್ಯಮೇವ ಇತಿ. ಏವಂ ಸ್ಥಿತೆ ಏತಾವತಾ ಯದಧೀತಂ ಇತಿ ಪ್ರಯೋಜನಂ ವಿವೃತಂ. ತಥಾ ಚ ತೇಸುರಾಃ ದುಷ್ಟಃ ಶಬ್ದಃ ಯದಧೀತಂ ಇತಿ ತ್ರಯಾಣಾಂ ಆನುಷಂಗಿಕ ಪ್ರಯೋಜನಾನಾಂ ಏತಾವತಾ ವಿಚಾರಃ ಸಂಪನ್ನಃ. ಇತಃ ಪರಂ ತದಗ್ರೆ ಪಠಿತಾನಾಂ ಆನುಷಂಗಿಕ ಪ್ರಯೋಜನಾನಾಂ ವಿಚಾರಃ ಕ್ರಿಯತೆ ಇತಿ ಶಂ.